समारम्भां त्वा गणपतिं हवामहे कविं कवीनामुपमिश्रवस्तमम् ज्येष्ठराजं ब्रह्मणां ब्रह्मणस्पत आनशृण्वन्नोतिभिः सीदसादनम् प्रणो देवी सरस्वती वाजेभिर्वाजनीवती धीनामवित्र्यवतु गुरुब्रह्मा गुरुर्विष्णुर्गुरुदेवो महेश्वरः गुरुः साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानाम् एकदन्तमुपास्महे वागीशाद्यास्व मनसः सर्वार्धानामुपक्रमे यं नत्वा कृतकृत्याः स्युः तं नमामि गजाननम्। शारदा शारदाम्बोजवदना वदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिः सन्निधिं क्रियात् ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविताशाखां वन्दे वाल्मीकिकोकिलं गोष्पदीकृतवारासुम् असकीकृतराक्षसं रामायण महामालारत्नं वन्दे नीलात्मजम् अंजनानन्दनं वीरं जानकी शोकनाशनं कपीशम् अक्षहन्तारं वन्दे लङ्काभयङ्करम् यत्र यत्र रघुनाथकीर्तनं तत्र तत्र कृतमस्तकाञ्जलिं बाष्पवारि परिपूर्णलोचनं मारुतिं नमत राक्षसान्तकं मनोजवं मारुततुल्यवेगं जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानरयूथमुख्यं श्रीरामदूतं शिरसा नमामि। वैदेहीसहितं सुरद्रुमतले हैमे महामण्डपे मध्ये पुष्पकमासने मणिमये वीरासने सुस्थितम् अग्रे वाचयति प्रभञ्जनसुते तत्त्वं मुनिभ्यः परं व्याख्यान्तं भरतादिभिः परिवृतं रामं भजे श्यामलं वामे भूमिसुता पुरश्च हनुमान् पश्चात् सुमित्रासुतः शत्रुघ्नो भरतश्च पार्श्वदलयोः वायुवादिकोणेषु च सुग्रीवश्च विभीषणश्च युवराट् तारासुतो जाम्बवान् मध्ये नीलसरोजकोमलरुचिं रामं भजे श्यामलं माता रामो मत्पिता रामभद्रो भ्राता रामो मत्सखा राघवेशः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं देवं नैव जाने न जाने। नमोऽस्तु रामाय सलक्ष्मणाय देव्यै च तस्यै जनकात्मजायै नमोऽस्तु रुद्रेन्द्रयमानिलेभ्यो नमोऽस्तु चन्द्रार्कमरुद्गणेभ्यः। ओं श्री सीतारामाभ्यां नमः। श्रीगुरुभ्यो नमः। हरिः ओं। हत्वा दूतं भीमबलं विराधं राक्षसं वने ततः सीतां परिष्वज्य समाश्वास्य च वीर्यवान् अब्रवील्लक्ष्मणं रामो भ्रातरं दीप्ततेजसं कष्टं वनमिदं दुर्गं न च स्म वनगोचराः अभिगच्छामहे शीघ्रं शरभङ्गं तपोधनम् आश्रमं शरभङ्गस्य राघवोऽभिजगामः तस्य देवप्रभावस्य तपसा भावितात्मनः समीपे शरभङ्गस्य ददर्श महदद्भुतं विभ्राजमानं वपुषा सूर्यवैश्वानरोपमम् अवरुह्य रथोत्सङ्गात् आकाशे विबुधानुगम् असंस्पृतं तं वसुधां ददर्श विबुधेश्वरम् सुप्रभाभरणं देवं विरजोऽम्बरधारिणं तद्विधैरेव बहुभिः पूज्यमानं महात्मभिः हरिभिर्वाजिभिर्युक्तम् अन्तरिक्षगतं रथं ददर्शादूरतत्तस्य तरुणादित्यसन्निभं पाण्डुराभ्रघनप्रख्यं चन्द्रमण्डलसन्निभम् अपश्य द्विमलं छत्रं चित्रमाल्योपशोभितं चामरव्यजने चाग्र्ये रुक्मदण्डे महाधने गृहीते वरनारीभ्यां धूयमाने च मूर्धनि गन्धर्वामरसिद्धाश्च बहवः परमर्षयः अन्तरिक्षगतं देवं वाग्भिर्यग्राभिरीडिते सह सम्भाषमाने तु शरभङ्गेन वासवे दृष्ट्वा शतक्रतुं तत्र रामो लक्ष्मणमब्रवीत् रामोधरधमुद्दिश्य लक्ष्मणाय प्रदर्शयन् अर्चिष्मन्तं श्रियाजुष्टम् अद्भुतं पश्य लक्ष्मण प्रतपन्तमिवादित्यम् अन्तरिक्षगतं रथं ये हयाः पुरुहूतस्य पुरा शक्रस्य न श्रुताः अन्तरिक्षगता दिव्याः त इमे हरयो ध्रुवम् इमे च पुरुषव्याघ्राये तिष्ठन्त्यभितो रथम्
शतं शतं कुण्डलिनो युवानः खड्गपाणयः विस्तीर्णविपुलो रस्काः परिघायुतबाहवः शोनां सुवसनाः सर्वे व्याघ्रा इव दुरासदाः उरो देशेषु सर्वेषां हाराज्वलनसन्निभाः रूपं बिभ्रति सौमित्रे 25 एतद्धि किल देवानां वयो भवति नित्यदा यथे मे पुरुषव्याघ्रा दृश्यन्ते प्रियदर्शनाः यहैव सह वैदेह्या मुहूर्तं तिष्ठ लक्ष्मणा यावज्जानाम्यहं व्यक्तं क एष द्युतिमान् रथे तमेव मुक्त्वा सौमित्रम् इहैव स्थीयतामिति अभिचक्राम काकुत्सः शरभङ्गाश्रमं प्रति ततः समभिगच्छन्तं प्रेक्ष्य रामं शचीपतिः शरभङ्गमनुप्राप्य विविक्त इदमब्रवीद् इहोपयात्यसौ रामो यावन्मां नाभिभाषते निष्ठां नयतु तावत्तु ततो मां द्रष्टुमर्हति जितवन्तं कृतार्थं च द्रष्टाहमचिरादिमं कर्म ह्यनेन कर्तव्यं महदन्यैः सुदुष्करं निष्पादयित्वा तत्कर्म ततो मां द्रष्टुमर्हति इति वज्रीतमामन्त्य मानयित्वा च तापसं रथेन हरियुक्तेन ययौ दिवमरिन्दमः प्रयाते तु सहस्राक्षे राघवः सपरिच्छदम् अग्निहोत्रमुपासीनं शरभङ्गमुपागमत् तस्य पादौ च संगृह्य रामः सीता च लक्ष्मणः निषेधुः समनुज्ञाता लब्धवासा निमन्त्रिताः ततः शक्रोपयानन्तु पर्यपृच्छत् स राघवः शरभङ्गश्च तत्सर्वं राघवायन्यवेदयत् मामेष वरदो राम ब्रह्मलोकं निनीशति जितमुग्रेण तपसा दुष्प्रापमकृतात्मभिः अहं ज्ञात्वा नरव्याघ्र वर्तमानमदूरतः ब्रह्मलोकं न गच्छामि त्वामदृष्ट्वा प्रियातिथिं त्वयाहं पुरुषव्याघ्र धार्मिकेन महात्मना समागम्य गमिष्यामि त्रिदवं देवसेवितम् अक्षया नरसार्धूला मया लोकाजिता शुभाः ब्रह्माश्च नाकपृष्ट्याश्च प्रतिगृह्णीष्व मामकान् एवमुक्तो नरव्याघ्रः सर्वशास्त्रविशारदः ऋषिना शरभङ्गेन राघवो वाक्यमब्रवीत् अहमेवाहरिष्यामि सर्वलोकान् महामुने आवासं त्वहमिच्छामि प्रतिष्ठमिह कानमे राघवेनैव मुक्तस्तु शक्रतुल्यबलेन वै शरभङ्गो महाप्राज्ञः पुनरेवाब्रवीद्वचः इह राम महातेजः सुतीक्ष्णो नाम धार्मिकः वसत्यरण्ये धर्मात्मा सते श्रेयो विधास्यति सुतीक्ष्णमभिगच्छत्वं शुचौ देशे तपस्विनं रमणीये वनोद्देशे सते वासं विधास्यति इमां मन्दाकिनीं राम प्रतिस्रोतामनुव्रजा नदीं पुष्पोडुपवहां तत्र तत्र गमिष्यसि एष पन्था नरव्याघ्र मुहूर्तं पश्यतात मां यावज्जहामि गात्राणि जीर्णां त्वजमिवोरगः ततोऽग्निं सुसमाधाय हत्वा चाज्येन मन्त्रविदुशरभङ्गो महातेजाः प्रविवेश हुतासनं तस्य रोमाणि केशांश्च ददाहाग्निर्महात्मनः जीर्णां त्वचं यथास्थीनि यच्च मांसं सशोणितं रामस्तु विस्मितो भ्रात्रा भार्यया च सहात्मवान् स च पावकसङ्कासः कुमारः समपद्यत उत्थायाग्निजयात्तस्मात् शरभङ्गो व्यरोचतः सलोकान् आहिताग्नीनां ऋषीणां च महात्मनां देवानां च व्यतिक्रम्यः ब्रह्मलोकं व्यरोचत स पुण्यकर्मा भुवने द्विजर्षभः पितामहं चानुचरं ददर्शः पितामहश्चापि समीक्षतं द्विजं ननन्द सुस्वागतमित्युवाचः। इत्यार्षे श्रीमद् रामायणे वाल्मीकिये आदिकाव्ये अरण्यकाण्डे 5मः सर्गः।
ఏతత్ఫలం రామచంద్రపాదారవిందార్పణమస్తు. స్వస్తి ప్రజాభ్యః పరిపాలయంతాం న్యాయేన మార్గేణ మహిం మహీషాః. గోబ్రాహ్మణేభ్యः శుభమస్తు నిత్యం. లోకాः సమస్తాः సుఖినో భవంతు. కాలే వర్షతు పర్జన్యః పృథివీ సస్యశాలినీ. దేశోऽयं క్షోభరహితో బ్రాహ్మణాः సంతు నిర్భయాः. అపుత్రాः పుత్రిణः సంతు పుత్రిణः సంతు పౌత్రిణः. అధనాः సధనాः సంతు జీవంతు శరదాం శతం. చరితం రఘునాథస్య శతకోటి ప్రవిస్తరం. ఏకైకమక్షరం ప్రోక్తం మహాపాతకనాశనం. శృణ్వన్ రామాయణం భక్త్యా యఃపాదం పదమేవ వా. సజాతి బ్రాహ్మణస్థానం బ్రహ్మణా పూజ్యతే సదా. రామాయ రామభద్రాయ రామచంద్రాయ వేధసే. రఘునాథాయ నాథాయ సీతాయాః పతయే నమః. మంగళం కోసలేంద్రాయ మహనీయ గుణాబ్దయే. చక్రవర్తితనూజాయ సార్వభౌమాయ మంగళం. కాయేన వాచా మనసేంద్రియైర్వా బుద్ధ్యాత్మనా వా ప్రకృతే స్వభావాత్ కరోమి యద్యత్ సకలం పరస్మై నారాయణాయేతి సమర్పయామి. యదక్షరపద